गं गणपतये नमः। ॐ गं गणपतये नमः। अणिमा महिमा चैव लघिमा गरिमा तथा प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेयाद्गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः। यतश्चाविरासीज्जगत् सर्वं वेत्तु तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो दैत्यसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाश्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविद्यास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति तायं गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतम् सदा तं गणेशं नमामो भजामः। अणिमा महिमा चैव लघिमा गरिमा तथा प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो गणाधिपः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः 12 नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। श्रीगणेशाय नमो नमः। श्रीगणेशार्पणमस्तु। ॐ गं गणपतये नमः। ॐ
अणिमा महिमा चैव लघिमा गरिमा तथा प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेयाद्गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः यतश्चाविरासीत् जगत् सर्वं वेत्तु तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो दैत्यसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः यतो वह्निभानुभवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाश्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविद्यास्तथानेकरूपाः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीतितायं गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतम् सदा तं गणेशं नमामो भजामः अणिमा महिमा चैव लघिमा गरिमा तथा प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो गणाधिपः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशेतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ गं गणपतये नमः ॐ गं गणपतये नमः श्रीगणेशाय नमो नमः श्रीगणेशार्पणमस्तु ॐ गं गणपतये नमः ॐ गं गणपतये नमः अणिमा महिमा चैव लघिमा गरिमा तथा
प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेयाद्गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः यतश्चाविरासीज्जगत्सर्वं वेत्तु तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो दैत्यसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः यतो वह्निभानुभवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाश्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तसन्तोषकः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविद्यास्तथानेकरूपाः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहीनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेतीति तायं गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतम् सदा तं गणेशं नमामो भजामः अणिमा महिमा चैव लघिमा गरिमा तथा प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो गणाधिपः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशेतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ गं गणपतये नमः ॐ गं गणपतये